दिवाकरपञ्चकम् अतुल्यवीर्यमुग्रतेजसं सुरं सुकान्तिमिन्द्रियप्रदं सुकान्तिदं कृपारसैकपूर्णमादिरूपिणं दिवाकरं सदा भजे शुभास्वरम् इनं महीपतिं च नित्यसंस्तुतं कलासुवर्णभूषणं व्रतस्थितम् अचिन्त्यमात्मरूपिणं ग्रहाश्रयं दिवाकरं सदा भजे शुभास्वरम् उषोदयं वसुप्रदं सुवर्चसं विदित्प्रकाशकं कविं कृपाकरं सुशान्तमूर्तिमूर्ध्वगं जगज्ज्वलं दिवाकरं सदा भजे शुभास्वरम् ऋषिप्रपूजितं वरं वियच्चरं परं प्रभुं सरोरुहस्य वल्लभं समस्तभूमिपं च तारकापतिं दिवाकरं सदा भजे शुभास्वरम् ग्रहादिपं गुणान्वितं च निर्जरं सुखप्रदं शुभाशयं भयापहं हिरण्यगर्भमुत्तमं च भास्करं दिवाकरं सदा भजे शुभास्वरम् इति श्रीदिवाकरपञ्चकं सम्पूर्णम्।